अभिवादये अहमस्मि नारायणदत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् DD न्यूज़ वार्ता प्रसारणे आदौ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य लखनऊ नगरे राष्ट्रप्रेरणास्थलस्य कुर्यात् समुद्घाटनम्। राष्ट्रनायकानां 65 फीट् समितोच्चाः कांस्यप्रतिमाः राष्ट्राय समर्पयेत्। सैव विशाल जनसभामपि सहैव तत्र सम्बोधयेत् प्रधानमन्त्री। भारत रत्नोपाधिभूषितं पूर्व प्रधानमन्त्रिणम् अटल बिहारी वाजपेयी वर्यं तस्याः एकाधिकशततम्याः जन्मजयन्त्याः अवसरे स्वश्रद्धं स्मरति अद्य सकलमपि राष्ट्रम्। प्रधानमन्त्री नरेन्द्र मोदी सदैव अटल इत्याख्यं स्थलविशेषं सम्प्राप्य श्रद्धाञ्जलिमपि समर्पयेत्। अरावली पर्वतमाला क्षेत्रे न भवेत् खनन कार्यम्। केन्द्र प्रशासनेन नव खनन पट्टिका विषये ख्यापितः पूर्ण प्रतिबन्धः। सम्बद्ध राज्येभ्यः तावत् प्रदत्तं गतः स्पष्टतः विनिर्देशः। बांग्लादेशे स्थितिः भयावहा। ढाका नगरे क्षिप्तम् अभवत् विस्फोटकम्। एकः मृतः अनेके च व्रणिताः। अद्य बांग्लादेशं प्राप्नुयात् तावत् खालिद जिया इत्येतस्याः पुत्रः तारिक रहमान इत्यसौ। अथ देशे जगति च सोत्साहम् आचर्यमाणमस्ति अद्य क्रिस्मस् पर्व। गिरिजागृहेषु विशेषप्रार्थनासभानां जायमानमपि सम्बद्धं विशेषायोजनम्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या देशवासिभ्यः व्याहृतवती शुभकामनाः। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी लखनऊ नगरे अद्य राष्ट्रप्रेरणास्थलस्य समुद्घाटनं कर्तुं सिद्धः। तत्र हि प्रधानमन्त्री राष्ट्रनायकानां 65 फीट् समितोच्चाः कांस्यप्रतिमाः अपि राष्ट्राय समर्पयेत्। सहैव असौ तत्र उपस्थितां विशालजनसभाम् अपि सम्बोधयेत्। अद्य सुशासन दिवसः आचर्यमाणः अस्ति। पूर्व प्रधानमन्त्रिणः अटल बिहारी वाजपेयी वर्यस्य जन्मजयन्ती सुशासन दिवसत्वेन आचर्यते। तावत् स्वीये कार्यकाले वाजपेयी वर्येण अनेक जनकेन्द्रितनीतयः समानीताः। जीवनपरिवर्तनकारिण्यः एताः नीतयः सामान्यजनानां जीवने धनात्मकं परिवर्तनम् आनीतवत्यः। वाजपेयी वर्यस्यैव दृष्टिविशेषं निध्याय प्रधानमन्त्री नरेन्द्र मोदी अद्य भारतस्य विकासक्रमे संलग्नः अस्ति। अवधातव्यमस्ति पूर्व प्रधानमन्त्रिणः भारतरत्न विभूषितस्य अटल बिहारी वाजपेयी वर्यस्य एषा हि एकाधिकैकशततमी जन्मजयन्ती अस्ति। तावत् प्रधानमन्त्री नरेन्द्र मोदी अद्य सदैव अटल इत्याख्यं स्थलं सम्प्राप्य तस्मै श्रद्धाकुसुमानि अर्पयेत्। देशस्य विविधेषु भागेषु क्रिस्मस् इत्येतत् पर्व सोत्साहं परिपाल्यते। तावत् अनेकनगरेषु जनाः उत्साहेन हर्षोल्लासेन च साकं प्रभोः ईसा मसीह इत्येतस्य जन्मदिनम् आचरन्ति। एतेन साकमेव प्रार्थनासभासु ईसाईधर्ममतावलम्बिनः जनाः प्रभोः ईशु इत्यस्य आगमनस्य गीतानि गीतवन्तः। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या तावत् क्रिस्मस् इत्येतस्य पर्वणः पूर्वसन्ध्यायां देशवासिभ्यः शुभकामनाः प्रदत्तवती। स्वकीयसन्देशे तया कथितं यत् क्रिस्मस् इत्येतस्य पर्व आनन्दस्य उत्साहस्य च पर्व अस्ति, यद्धि प्रेम्णः करुणायाः च सन्देशं प्रयच्छति। राष्ट्रपतिवर्या यीशुमसीहद्वारा मानवकल्याणार्थं कृतं त्यागमपि भृशं स्मृतवती। केन्द्र प्रशासनेन संसूचितमस्ति यत् अरावली पर्वतमाला क्षेत्रे खननकार्यं कथमपि न भवेत् इति। तावत् नव खननपट्टिका विषये अपि पूर्णप्रतिबन्धः ख्यापितः अस्ति। अथ सम्बद्धराज्येभ्यः अपि स्पष्टनिर्देशः प्रदत्तं गतः यत् खननकार्यं तत्र न भवेत् इति।
व्यावहारिकात् नवाङ्ग्लवर्षात् पूर्वं केन्द्रप्रशासनेन दिल्लीवासिभ्यः महनीयम् उपायनं प्रदत्तमस्ति। ह्यस्तने केन्द्रीयमन्त्रिमण्डलीय उपवेशने दिल्ली मेट्रो रेल परियोजनायाः विस्ताराय निर्णयः जातः। केन्द्रीयमन्त्री अश्विनी वैष्णवः एतत्सम्बद्धस्य निर्णयस्य विषये सूचयन् उक्तवान् यत् मेट्रो रेल परियोजनायाः पञ्चमं चरणं केन्द्रप्रशासनेन अभ्युपगतमस्ति। मेट्रो रेल परियोजनायाः पञ्चमं चरणमेतत् 16 किलोमीटर् मितं लम्बितं स्यात्, यत्र 13 स्थानकानि भवेयुः। एतत् क्रमिकपरियोजनार्थं 12 सहस्रकोटिरूप्यकाणि अभ्युपगतानि सन्ति, यत्र मार्गत्रयमालक्ष्य सर्वं मेट्रो रेल परिचालनगतं विनिर्माणकार्यम् अचिरात् आरब्धं स्यात्। एवं दिल्ली मेट्रो रेल मार्गस्य विस्तारः 400 किलोमीटर् मानादपि अधिकः जायेत इति आकलनप्रियेभ्यः विज्ञेयं तथ्यम्। आज जो अप्रूवल हुआ है वो बहुत इंपॉर्टेंट है। इसको फेज 5A कहा जाएगा। दिस विल बी दिल्ली मेट्रो फेज 5A। 13 स्टेशन इसमें बनेंगे, 10 अंडरग्राउंड एंड 3 एलिवेटेड स्टेशंस। 16 किलोमीटर्स नई लाइन इसमें बनेगी, 16 किलोमीटर्स, एंड द टोटल इन्वेस्टमेंट विल बी 12,015 करोड़। At an investment of 12,015 crore, 16 kilometers will be added to the Delhi Metro line, Delhi Metro network, with 13 more stations, 13 new stations. With this, Delhi Metro network will cross 400 kilometers. दिल्ली मेट्रो रेल परियोजनायाः विस्ताराय ह्यस्तनं केन्द्रीय मन्त्रिमण्डलेन विहितं निर्णयम् अभिलक्ष्य प्रधानमन्त्री नरेन्द्र मोदी एक्स इत्याख्ये सामाजिकान्तर्जालफलके लिखितवान्। दिल्ल्याः आधारभूतसंरचना इतोपि महनीयां वृद्धिम् अवाप्नोत्। मेट्रो रेल परियोजनायाः पञ्चमचरणस्य अन्तर्गतं नवीनाय मार्गत्रयाय केन्द्रप्रशासनस्य अभ्युपगमेन अस्मदीयराजधान्याः मेट्रो रेलमार्गस्य विस्तारः स्यात्, येन च अत्रत्यं जीवनं सरलं स्यात्, किं वा एतेन जनसम्मर्दः अपि कथञ्चित् अल्पः भवेत् इति। इसरो इत्येतेन नाम भारतीयान्तरिक्षानुसन्धानसङ्घटनेन विश्वस्य बृहत्तमस्य वाणिज्यिकसञ्चारोपग्रहस्य ह्यः सफलतापूर्वकं प्रक्षेपणं विधाय नवीनः इतिहासः सृष्टः। आन्ध्रप्रदेशस्य श्रीहरिकोटास्थ-सतीश-धवनान्तरिक्षकेन्द्रात् गतदिने प्रातःकाले एव सर्वाधिकभारयुतं LV-M3M6 इत्याख्यं बाहुबली इत्येवं प्रसिद्धं प्रक्षेपकं क्षेपितमभवत्। एतद्धि अभियानम् इसरो इत्यस्य अथ संयुक्तराज्यामेरिकादेशस्य समवायस्य AST स्पेस मोबाइल इत्यस्य च मध्ये जातायाः व्यावसायिकसहमतेः अन्तर्भूतमस्ति। एतस्य अभियानस्य अन्तर्गतम् इसरो इत्येतेन LV-M3M6 इत्यस्मात् प्रक्षेपकात् ब्लूबर्ड ब्लॉक 2 इत्याख्यः उपग्रहः पृथिव्याः निम्नकक्षायां सम्प्रेषितः। अवधातव्यमस्ति यत् एष उपग्रहः आगामिवंशक्रमस्य सञ्चारयुतः उपग्रहः अस्ति, यः अशेषे हि विश्वे प्रत्यक्षरूपेण स्मार्टफोन इत्येतत् आधुनिकसौविध्यसमन्वितं दूरभाषयन्त्रं यावत् हाई स्पीड सेल्युलर ब्रॉडबैंड इत्येताम् अत्यधिकतीव्रतायुताम् अन्तर्जालसेवां प्रापयिष्यति। तावत् इसरो इत्यस्य अध्यक्षः डॉक्टर वी नारायणन् इत्यसौ एतस्मिन् विषये विशिष्य संसूचितवान् यत् अधुना यावत् भारतस्य प्रक्षेपणवाहनेन उत्थापितः सर्वाधिकः भारयुतः उपग्रहः एष आसीत् इति। This is our 104th launch from Sriharikota. Also, the 9th successful mission of LV-M3 launch vehicle, demonstrating its 100% reliability. As all of you may recall, we had the LV-M3 launch just last month, 2nd November 2025. This is also the first time we have a back-to-back mission of LV-M3 within just 52 days. It's a great achievement and a great target achieved as per the vision of our Honorable Prime Minister of India. केन्द्रीय गृह सहकारिता मंत्री अमित शाह हरियाणा राज्यस्य पंचकूला क्षेत्रे सततकृष्यां सहकारितायाः भूमिका इत्येतं विषयम् अवलम्ब्य आयोजिते सहकारी सम्मेलने ह्यः सम्मिलितः जातः। अत्र तेन उद्घुष्टं यत् हरियाणा राज्यस्य कृषकैः वीरैः त्रिवर्णध्वजः सगौरवं समुत्तोलितः अस्ति। पूर्वं संयुक्तराज्यामेरिकादेशात् रक्तिमगोधूमस्य आयाताय वयं विवशाः स्म, परं हरियाणा पञ्जाबगता भूमिः अन्नोत्पादनदिशि सकलमपि देशं
आत्मनिर्भरं विहितवती इति निस्संशयम्। मोर्चा कोई भी हो, मैदान कोई भी हो, हरियाणा का किसान, हरियाणा का जवान और हरियाणा का खिलाड़ी, इसने हर मोर्चे पर हमारे तिरंगे को शान से ऊपर उठाने में भारत का सम्मान किया। आज भी देश के विकास का इतिहास जब कोई अध्ययन करता है तो वो कालखंड को भूल नहीं सकते। उस वक्त तो हमारी आबादी बहुत कम थी, फिर भी वो आबादी को खाने के लिए अमेरिका से लाल गेहूं मंगाने पड़ते थे। ये हरियाणा और पंजाब की ही भूमि है जिसने देश को अनाज के मामले में आत्मनिर्भर कर दुनिया में सम्मान दिलाने का काम किया। बिहार राज्यस्य राजगीरनगरे नालंदा साहित्योत्सवस्य आयोजनं जायमानमस्ति। बिहार राज्यस्य राज्यपालः आरिफ मोहम्मद खान इत्यसौ आयोजनस्य एतस्य मुख्यातिथित्वं भजमानः उद्घाटनमपि अचिरात् विहितवान्। पञ्चदिवसीयस्य एतस्य साहित्योत्सवस्य समापनं तावत् अद्य स्यात्। ध्यातव्यमस्ति यत् अत्र भारतीयाः वैदेशिकाः च प्रख्याताः साहित्यकाराः, विचारकाः, कलाकाराः अपि भागं गृह्णन्ति। साहित्योत्सवस्य मुख्यविषयः बिहारराज्यस्य प्रदेशस्तरीयभाषासु भोजपुरी, मैथिली, मगही, अंगिका, वज्जिका इत्येतासु बलप्रदानमस्ति। समग्रतः एतासां भाषाणां संरक्षणं निध्याय तदाधृताः साहित्यपरम्पराः आधुनिके प्रविधिमये युगे अपि प्रासङ्गिकतां भजेयुः इत्येतदर्थमत्र गहनविमर्शः जायमानः। बांग्लादेशे हिन्दुजनानां दमनार्थं विधीयमानं हिंसाचरणम् अवलम्ब्य भारतस्य विविधेषु नगरेषु विरोधप्रदर्शनं जायमानमस्ति। तावत् सततं जायमानानि विरोधप्रदर्शनानि समीक्ष्य स्थानीयप्रशासनपक्षतः अधिकावधानं विधाय संवेदनशीलक्षेत्रेषु अतिरिक्तानि आरक्षिबलानि अपि नियोज्यमानानि सन्ति। प्रवर्धमानानां विरोधप्रदर्शनानां कारणात् भारत बांग्लादेश देशयोः मिथः राजनयगतसम्बन्धाः अपि दुष्प्रभाविताः भवन्ति इति अवलोक्यमानम्। भारतम् एतन्मध्ये बांग्लादेशे निवसताम् अल्पसंख्याकानां सुरक्षां प्रति पुनरपि चिन्तां प्रकटय्य तत्रत्यां स्थितिम् इतोपि सावधानरीत्या वीक्षमाणमस्ति। संयुक्तराज्य अमेरिकादेशस्य अनेक सांसदाः बांग्लादेशस्य मध्यवर्ति प्रशासनं प्रति पत्रं विलिख्य सञ्चेतनापुरस्सरं यथा कथञ्चित् विरोधं प्रदर्शितवन्तः। सांसदैः मध्यवर्ति प्रशासनस्य मुख्यपरामर्शदात्रे मोहम्मद यूनुस इत्येतस्मै पत्रं विलिखितम्। एतस्मिन् हि पत्रे तैः सांसदैः लिखितं यत् यदि आगामि फेब्रुवरी मासे भविष्यमाणात् निर्वाचनात् पूर्वं राजनीतिकदलानां सहभागितायाम् अवरोधः स्थापितः स्यात् तत्र स्वतन्त्रं निष्पक्षं च निर्वाचनं न सम्भवेत् इति। तैः चिन्ता प्रकटिता यत् यदि प्रशासनं राजनीतिकदलानां कार्यजातादिकं निलम्बितं कुर्यात् उत वा पुनः विवादपरम् अन्ताराष्ट्रियापराधन्यायाधिकरणं तत्रत्यं समारभेत तर्हि निर्वाचनप्रक्रियायां जनानां विश्वासोद्गमः अपि न भवेत् इति। साम्प्रतं क्रीडावार्ता। विजय हजारे ट्रॉफी इत्येतस्यां प्रतियोगितायां मुम्बईदलपक्षतः क्रीडन् रोहित शर्मा शताधिकधावनाङ्कानाम् अर्जनपुरस्सरं विशिष्टं प्रदर्शनं विहितवान्। रोहित शर्मणा सिक्किमदलविरुद्धं 94 कन्दुकेषु 9 षट्कैः 18 चतुष्कैः च सह 55 धावनाङ्काः अर्जिताः। एतद् विशिष्टप्रदर्शनबलात् मुम्बईदलं सिक्किमदलविरुद्धम् 8 स्तोभरक्षापुरस्सरं विजयम् अवाप्तवान्। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।